कुवलयनिभा कौशेयार्धोरुकामुकुटोज्ज्वला हलमुसलिनी सद्भक्तेभ्यो वराभयदायिनी कपिलनयना मध्ये क्षामा कठोरघनस्तनी जयति जगतां मातः सा ते वराहमुखी तनुः तरति विपदो घोरा दूरात् परिह्रियते भयं स्खलितमतिभिर्भूतप्रेतैः स्वयं व्रियते श्रिया क्षिपयति रिपूनीष्टे वाचाम्रणे लभते जयं वशयति जगत्सर्वं वाराही यस्त्वयि भक्तिमान् स्तिमितगतयः सीदद्वाचः परिच्युतहेतयः क्षुभितहृदयाः सद्यो नश्यदृशो गलितौजसः भयपरवशा भग्नोत्साहाः पराहतपौरुषाः भगवति पुरस्त्वद्भक्तानां भवन्ति विरोधिनः किसलय मृदुर्हस्तः क्लिश्येत कन्दुकलीलया भगवति महाभारः क्रीडा सरोरुहमेव ते तदपि मुसलं धत्से हस्ते हलं समयद्रुहां हरसि च तदाघातैः प्राणानहो तव साहसं जननि नियतस्थाने त्वद्वामदक्षिणपार्श्वयोर्मृदुभुजलता मन्दोक्षेप प्रवातितचामरे सततमुदिते गुह्याचारद्रुहां रुधिरासवैरुपशमयतां शत्रून् सर्वानुभे मम दैवते हरतु दुरितं क्षेत्राधीशः स्वशासनविद्विषां रुधिरमदिरामत्तः प्राणोपहारबलिप्रियः अविरतचटत्कुर्वद्दं श्रास्तिकोटिरटन्मुखो भगवति सते छिण्डोचण्डः सदा पुरतः स्थितः क्षुभितमकरैर्वीची हस्तोपरुद्धपरस्परैश्चतुरुदधिभिः क्रान्ता कल्पान्तदुर्ललितोदकैः जननि कथमुत्तिष्ठेत् पातालसर्पबिलादिला तव तु कुटिले दंष्ट्राकोटीन चेदवलम्बनम् तमसि बहुले शून्याटव्यां पिशाचनिशाचर प्रमथकलहे चोरव्याघ्रोरगद्विपसङ्कटे क्षुभितमनसः क्षुद्रैस्यैकाकिनोऽपि कुतो भयं सकृदपि मुखे मातस्त्वन्नाम सन्निहितं यदि विदितविभवं हृद्यैः पद्यैर्वराहमुखीस्तवं सकलफलदं पूर्णं मन्त्राक्षरैरिममेव यः पठति स पटुः प्राप्नोत्यायुश्चिरं कवितां प्रियां सुतसुखधनारोग्यं कीर्तिं श्रियं जयमुर्वराम् इति श्री वराहमुखी स्तवः।